स्वपरिचय। मम नाम निर्मलः अस्ति। मम पितॄनाम अजयभाई अस्ति। मम मातॄनाम लाचुबहन अस्ति। मम महाविद्यालयस्य नाम रघुपुर कन्नड शिक्षण महाविद्यालय अस्ति। मम अनुजभ्राता नाम निर्भाई अस्ति। अहं गंटोली ग्रामे निवासं करोमि। अहं गुजराती भाषा एवं हिंदी भाषा वदामि। मम मुख्यविषयः सामाजिक विज्ञानः अस्ति। अहं चतुर्थसत्रे अभ्यासं करोमि। अहं भारतीय शिक्षण प्रशिक्षण मंडलस्य विद्यार्थी अस्मि। मम मातृभाषा गुजराती अस्ति। मम दिनचर्या कथितम्। मम नाम निर्मलः अस्ति। अहं प्रातः काले 5:05 उत्तिष्ठामि। अनन्तरं दन्तधावनं च स्नानादि दैनिकक्रियाः करोमि। 6:00तः 6:15 व्यायामं करोमि। तत्पश्चात् योगं च प्राणायामं करोमि। 7:00 ईश्वरं स्मरामि। 7:30 वर्तमानपत्रस्य वाचनं करोमि। 8:00 अल्पाहारं करोमि। अनन्तरं दुग्धं पिबामि। 10:00 स्वाध्यायं करोमि। 11:00 भोजनं करोमि। 12:00 विद्यालयं गच्छामि। विद्यालयं गत्वा प्रथमं प्रार्थनां कुर्मः। विद्यालये विद्यमानान् विविधान् विषयान् अभ्यासं करोमि। 4:00 पुस्तकालये गत्वा पठामि। सायंपादं 6:00 अहं गृहं गच्छामि। अहं 7:30 दूरदर्शनं पश्यामि। अहं 8:00 परिवारेण सह भोजनं करोमि। 9:00 मम मोबाइल फोन पश्यन्ति। 10:00 शयनं करोति।